चतुश्चत्वारिंशः सर्गः जम्बुमालिवधः। सन्दिष्टो राक्षसेन्द्रेण प्रहस्तस्य सुतो बली जम्बुमाली महादंष्ट्रो निर्जगामधनुर्धरः रक्तमाल्याम्बरधरः स्रग्वीरुचिरकुण्डलः महान् विवृत्तनयनः चण्डः समरदुर्जयः धनुश्चक्रधनुः प्रख्यम् महद्रुचिरसायकम् विस्फारयाणो वेगेन वज्राशनिसमस्वनम् तस्य विस्फारघोषेण धनुषो महता दिशः प्रदिशश्च नभश्चैव सहसा समपूर्यत रथेन खरयुक्तेन तमागतमुदीक्ष्य सः हनुमान् वेगसम्पन्नो जहर्ष च ननाद च तं तोरणविटङ्कस्थम् हनुमन्तम् महाकपिम् जम्बुमाली महाबाहुः विव्याध निशितैः शरैः अर्धचन्द्रेण वदने शिरस्येकेन कर्णिना बाह्वोर्विव्याधनाराचैः दशभिस्तम् कपीश्वरम् तस्य तच्छुशुभे ताम्रम् शरेणाभिहतम् मुखम् शरदीवाम्बुजम् फुल्लम् विद्धम् भास्कररश्मिना तत्तस्य रक्तम् रक्तेन रञ्जितम् शुशुभे मुखम् यथाकाशे महापद्मम् सिक्तम् चन्दनबिन्दुभिः चुकोपबाणाभिहतो राक्षसस्य महाकपिः ततः पार्श्वेति विपुलाम् ददर्श महतीम् शिलाम् तरसा ताम् समुत्पाट्य चिक्षेप बलवद्बली ताम् शरैर्दशभिः क्रुद्धः ताडयामास राक्षसः विपन्नम् कर्म तद्दृष्ट्वा हनुमांश्चण्डविक्रमः सालम् विपुलमुत्पाट्य भ्रामयामास वीर्यवान् भ्रामयन्तम् कपिम् दृष्ट्वा सालवृक्षम् महाबलम् चिक्षेप सुबहून् बाणान् जम्बुमाली महाबलः सालम् चतुर्भिश्चिच्छेद वानरम् पञ्चभिर्भुजे शिरस्येकेन बाणेन दशभिस्तु स्तनान्तरे सशरैः पूरिततनुः क्रोधेन महतावृतः तमेव परिघम् गृह्य भ्रामयामास वेगतः अतिवेगोऽतिवेगेन भ्रामयित्वा बलोत्कटः परिघम् पातयामास जम्बुमालेर्महोरसी तस्य चैव शिरो नास्ति न बाहू न च जानुनी न धनुर्न रथो नाश्वाः तत्रादृश्यन्त नेषवः सहतस्तरसा तेन जम्बुमाली महाबलः पपात निहतो भूमौ चूर्णिताङ्गविभूषणः जम्बुमालिम् च निहतम् किङ्करांश्च महाबलान् चुक्रोधरावणः श्रुत्वा कोपसंरक्तलोचनः सरोषसंवर्तितताम्रलोचनः प्रहस्तपुत्रे निहते महाबले अमात्यपुत्रानतिवीर्यविक्रमान् समादिदेशासु निशाचरेश्वरः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् सुन्दरकाण्डे जम्बुमालिवधो नाम चतुश्चत्वारिंशः सर्गः।